ब्रह्म वैवर्त पुराणम गणेश खंड सप्तमो अध्याय पार्वती कृतम श्री कृष्ण स्तोत्र कथनम नारायण उवाच हरे राज्ञां समादाय हर संहृष्ट मानसः उवाच पार्वतीं प्रीत्या हरे संलाप मंगलम् शिवाज्ञां च समादाय शिवा संहृष्ट मानसा वाद्यं च वादयामास मंगलम् मंगलव्रते सुस्नाता सुदति शुद्धा बिभ्रते धौतवाससी संस्थाप्य रत्नकलशं शुक्लधान्योपरिस्थिरम् आम्रपल्लव संयुक्तम् पलाक्षत सुशोभितम् चंदना गुरु कस्तूरी कुंकुमेन विराजितम् रत्नासनस्ता रत्नाढ्या रत्नोद्भव सुता सती रत्नसिंहासनस्तांश्च संपूज्य मुनि पुंगवान् रत्नसिंहासनस्तं च संपूज्य सुपुरोहितं चंदना गुरु कस्तूरी रत्नभूषण भूषितं संस्थाप्य पुरतो भक्त्या दिक्पालान् रत्नभूषितान् देवान् नरांश्च नागांश्च समर्च्य विधिबोधितम् समर्च्य परया भक्त्या ब्रह्म विष्णु महेश्वरान् चंदना गुरु कस्तूरी कुंकुमेन विराजितान् वह्निशुद्धै सुवस्त्रैश्च तद्रत्नैर्भूषणैस्तथा पूजाद्रव्यैश्च विविधैः पूजितान् पुण्यके मुने समारेभे व्रतं देवे स्वस्ति वाचन पूर्वकम् आवाह्याभीष्टदेवतम् श्रीकृष्णं मंगले घटे भक्त्या ददौ क्रमेणैव चोपचारांस्तु षोडश यानि व्रते विधेयानि देयानि विविधानि च प्रददौ तानि सर्वाणि प्रत्येकं फलधानि च व्रतोक्तमुपहारं च दुर्लभं भुवनत्रये तच्च सर्वं ददौ भक्त्या सुव्रते सुव्रता सती दत्त्वा द्रव्याणि सर्वाणि वेदमन्त्रेण सा सती होमं चकारयामास त्रिलक्षं तिलसर्पिषाः भ्रमणान् भोजयामास पूजयित्वा तिथिं तथा भोजयामास सा देवी सुव्रते सुव्रता सती प्रत्यहं सविधानं च चक्रे सा पूर्णवत्सरम् समाप्ति दिवसे विप्र सामुवाच पुरोहितः सुव्रते सुव्रते मह्यं
देहि त्वं पथे दक्षिणाम् इति तद्वचनं श्रुत्वा विलप्य सुरसंसदे मूर्छां प्राप महामाया माया मोहित चेतसा तां च ते मूर्छितां दृष्ट्वा प्रहस्य मुनिपुङ्गवाः शङ्करं प्रेषयामासुर् ब्रह्मा विष्णुश्च नारद सम्प्रार्थित सभासद्भिः शिवां बोधयितुं तदा शिव समुद्यमं चक्रे प्रवक्तुं वदतां वरः महादेव उवाच उत्तिष्ठ भद्रे भद्रं ते भविष्यति न संशयः साम्प्रतं चेतनं कृत्वा मदीयं वचनं शृणु शिवः शिवान्तामित्युक्त्वा शिवः शिवान्तामित्युक्त्वा शुष्ककण्ठोष्ठतालुकां वक्षसि स्थापयामास कारयामास चेतनां हितं सत्यं मितं सर्वं परिणामः सुखवहम् यशस्करं च फलदं प्रवक्तुमुपचक्रमे शृणु देवे प्रवक्ष्यामि यद्वेदेन निरूपितं सर्वसम्मतमिष्टं च धर्मार्थं धर्मसंसदि सर्वेषां कर्मणां देवी सारभूता च दक्षिणा यशोदा फलदा नित्यं धर्मिष्ठे धर्मकर्मणि दैवं वा पैतृकं वापि नित्यं नैमित्तिकं प्रिये यत्कर्म दक्षिणाहीनं तत्सर्वं निष्फलं भवेत् दाता च कर्मणा तेन कालसूत्रं व्रजेध्रुवं देहान्ते धैन्यमाप्नोति शत्रुणा परिपीडितः दक्षिणा विप्रमुद्दिश्य तत्कालं तु न दीयते तन्मुहूर्ते व्यतीते तु दक्षिणा द्विगुणा भवेत् चतुर्गुणा दिनातीते पक्षे शतगुणा भवेत् मासे पञ्चशतगुणा स्यात् षण्मासे तच्चतुर्गुणा संवत्सरे व्यतीते तु कर्म तन्निष्फलं भवेत् दाता च नरकं याति यावद्वर्षसहस्रकम् पुत्रपौत्र धनैश्वर्यं क्षयमाप्नोति पातकात् धर्मो नष्टो भवेत् तस्य धर्महीने च कर्मणि विष्णुरुवाच रक्षस्व धर्मं धर्मिष्ठे धर्मज्ञे धर्मकर्मणि सर्वेषां च भवेत् रक्षा स्वधर्मपरिपालने ब्रह्मोवाच यश्च केन निमित्तेन न धर्मं परिरक्षति धर्मे नष्टे च धर्मज्ञे तस्य कर्ता विनश्यति धर्म उवाच मां रक्ष यत्नतः साध्वे प्रदाय पति दक्षिणां मयि स्थिते महासाध्वे सर्वं भद्रं भविष्यति
देवा ऊचुहु धर्मं रक्ष महासाध्वे कुरु पूर्णं व्रतं सती वयं तव व्रते पूर्णे कुरुमस्त्वां पूर्णमानसां मुनय ऊचुहु कृत्वा साध्वि पूर्णहोमं देहि विप्राय दक्षिणां स्थितेष्वस्मासु भुविते किम भद्रं भविष्यति। सनत्कुमार उवाच शिवे शिवं देहि मह्यं न चेद्व्रतः फलं त्यज सुचिरं संचितस्यापि स्वात्मनस्तपसः फलम्। कर्मण्य दक्षिणे साध्वे यागस्याहं तु तत्फलम् प्राप्स्यामि यजमानस्य सम्पूर्णं कर्मणफलम्। पार्वती उवाच किं कर्मणा मे देवेशाः किं मे दक्षिणया मुने किं पुत्रेण च धर्मेण यत्र भर्ता च दक्षिणा। वृक्षार्चने फलं किं वै यदि भूमिर्न चार्च्यते गते च कारणे कार्यं कुतः सस्यं कुतः फलम्। प्राणास्त्यक्ता स्वेच्छया चेद्देहे स्यात् किं प्रयोजनम्। दृष्टिशक्ति विहीनेन चक्षुषा किं प्रयोजनम्। शतपुत्रः समस्वामी साध्वीनां च सुरेश्वराः यदि भर्ता व्रते देयं किं व्रतेन सुतेन वा। भर्तुरंशश्च तनयः केवलं भर्तृ मूलकः यत्र मूलं भवेद् भ्रष्टं तद्वाणिज्यं च निष्फलम्। विष्णुरुवाच पुत्रादपि परस्वामी धर्मश्च स्वामिनः परः नष्टे धर्मे च धर्मिष्टे स्वामिना किं सुतेन वा। ब्रह्मोवाच स्वामिनश्च परो धर्मो धर्मात् सत्यं च सुव्रते सत्यं संकल्पितं कर्म न तु भ्रष्ट कुरु व्रतम्। पार्वत्युवाच निरूपितश्च वेदेषु स्वशब्दो धनवाचकः सद्यस्यास्तीति स स्वामी वेदज्ञे शृणो मद्वचः तस्य दाता सदा स्वामी न च स्वं स्वामी तं लभेत्। अहो व्यव्यस्था भवतां वेदज्ञानामबोधतः। धर्म उवाच पत्नी विनान्यं स्वं साध्वे स्वामिनं दातुमक्षमा दंपते ध्रुवमेकांगौ द्वयोर्दाने द्वकौ समौ। पार्वत्युवाच पिता ददाति जामात्रे स च गृह्णाति तत्सुतां न श्रुतं विपरीतं च श्रुतो श्रुतिपरायणाः। देवा ऊचुः बुद्धिस्वरूपा त्वं दुर्गे बुद्धिमन्तो वयं त्वया वेदज्ञे वेदवादेषु के वा त्वां जेतुमीश्वराः।
निरूपिता पुण्यकेतु व्रते स्वामी च दक्षिणा श्रुतो श्रुतो यस्स धर्मो श्रुतो श्रुतो यस्स धर्मो विपरीतो ह्यधर्मकः। पार्वत्युवाच केवलं वेदमाश्रित्य ककरोति विनिर्णयम् बलवान् लौकिको वेदा लोकाचारं च कस्यजेत्। वेदे प्रकृते पुंसाश्च गरीयान् पुरुषो ध्रुवं निबोधत सुरा प्राज्ञा बालाहं कथयामि किम्। बृहस्पतिरुवाच न पुमांसं विना सृष्टिर्न साध्वि प्रकृतिं विना श्रीकृष्णश्च द्वयो सृष्टा समौ प्रकृति पुरुषो। पार्वत्युवाच सर्वसृष्टा च यकृष्णः सोमशेन स गुण पुमान् पुमान् गरीयान् प्रकृते तथैव न ततश्च सा। एतस्मिन्नन्तरे देवा मुनयस्तत्र संसदि रत्नेन्द्रसाररचितम् आकाशे ददृशूरखम्। पार्षदे सम्परिवृतं सर्वैश्यामैश्चतुर्भुजैः वनमाला परिवृतैरत्नभूषणभूषितैः अवरुह्य ततो यानात् आजगाम सभातलम् तुष्टुवस्तं सुरेन्द्रास्ते देवं वैकुण्ठवासिनम्। शङ्खचक्र गदा पद्म धरमीशं चतुर्भुजं लक्ष्मी सरस्वती कांतं शांतं तं सुमनोहरं सुखदृश्यमभक्तानां अदृश्यं कोटि जन्मभिः कोटिकन्दर्पलावण्यं कोटिचन्द्रसमप्रभम्। अमूल्यरत्नरचित चारुभूषणभूषितं सेव्यं ब्रह्मादिदेवैश्च सेवकैः सततं स्तुतम्। तद्भासा सम्परिच्छन्नैर्वेष्टितं च सुरर्षिभिः वासयामास तं ते च रत्नसिंहासने वरे। सम्प्रणेमुश्च शिरसा ब्रह्मशक्तिशिवादयः सम्पुटाञ्जलयः सर्वे पुलकाङ्गाश्रुलोचनाः। सस्मितस्तांश्च पप्रच्छ सर्वं मधुरया गिरा प्रबोधित सुबोधज्ञः प्रवक्तुमुपचक्रमे। नारायण उवाच सह बुद्ध्या बुद्धिमन्तो न वक्तुमुचितं सुराः सर्वे शक्त्या यया विश्वे शक्तिमन्तो हि जीविनः। ब्रह्मादितृणपर्यन्तं सर्वं प्राकृतिकं जगत् सत्यं सत्यं विना मां च मया शक्ति प्रकाशिता। आविर्भूता च सामत्तः सृष्टौ देवी मदिच्छया तिरोहिता च साध्येषे सृष्टिसंहरणे मयि। प्रकृति सृष्टिकर्त्री च सर्वेषां जननी परा मम तुल्या च मन्माया तेन नारायणी स्मृता।
सुचिरं तपसा तप्तं शंभुना ध्यायता च मां तेन तस्मै मया दत्ता तपसां फलरूपिणी व्रतं च लोक शिक्षार्थं अस्यान स्वार्थमेव च स्वयं व्रतानां तपसां फलदात्री जगत्त्रये मायया मोहिता सर्वे किमस्या वास्तवं व्रतं साध्यमस्या व्रतफलं कल्पे कल्पे पुनः पुनः सुरेश्वरा मदंशाश्च ब्रह्मशक्ति महेश्वराः कला कलांश रूपाश्च जीविनश्च सुरादयः मृदा विना घटं कर्तुं कुलालश्च यथाक्षमः विना स्वर्णं स्वर्णकारः कुण्डलं कर्तुमक्षमः विना शक्त्या तताहं च स्वसृष्टिं कर्तुमक्षमः शक्तिप्रदाना सृष्टिश्च सर्वदर्शनसम्मता अहमात्मा हि निर्लिप्तो दृश्यसाक्षी च देहिनां देहा प्राकृतिका सर्वे नश्वरा पांचभौतिकाः अहं नित्य शरीरी च भानुविग्रह विग्रहः सर्वाधारा सा प्रकृतिः सर्वात्माहं जगत्सु च अहमात्मा मनो ब्रह्मा ज्ञानरूपो महेश्वरः पंच प्राणा स्वयं विष्णोर्बुद्धि प्रकृतिरीश्वरी मेधा निद्रादयश्चैताः सर्वाश्च प्रकृते कलाः सा च शैलेन्द्रकन्यैषा स्विति वेदे निरूपितम् अहं गोलोकनाथश्च वैकुण्ठेश सनातनः गोपी गोपै परिवृतस्तत्रैव द्विभुज स्वयं चतुर्भुजोऽत्र देवेश लक्ष्मीश पार्षदैर्वृतः ऊर्ध्वं परश्च वैकुण्ठात् पञ्चाशत्कोटियोजनात् ममाश्रयश्च गोलोको यत्राहं गोपिकापतिः व्रतारोध्य स द्विभुजः स च तत्फलदायकः यद्रूपं चिन्तयेद्योगे तच्च तत्फलदायकः व्रतं पूर्णं कुरु शिवे शिवं दत्त्वा च दक्षिणां पुनः समुच्चितं मूल्यं दत्त्वा नात्तगृहीष्यसि विष्णुदेहा यथा गावो विष्णुदेहस्तथा शिवः द्विजाय दत्त्वा गोमूल्यं गृहाणस्वामिनं शुभे यज्ञपत्नीं यथा दातुं क्षमस्वामी तथैव तु तथा सा स्वामिनं दातुं ईश्वरोऽतिश्रुतेर्मतम् इत्युक्त्वा स सभामध्ये तत्रैवान्तरधीयत हृष्टास्ते सा च संहृष्टा दक्षिणां दातुमुद्यता कृत्वा शिवा पूर्णहोमं स शिवं दक्षिणां ददो स्वस्तीत्युक्त्वा च जग्राह कुमारो देव संसदि उवाच दुर्गा संत्रस्ता शुष्कणुं तष्ट तालुका उवाच दुर्गा
संत्रस्ता शुष्कंठौष्टतालुका कृतांजलि पुट विप्रम हृदयेन विधूयता। पार्वती उवाच गोमौल्यं मत्पते समं इति वेदे निरूपितं गवां लक्ष्यं प्रयच्छामि देहे मत्स्वामिनं द्विज तदा दास्यामि विप्रभ्यो दानानि विविधानि च आत्महीनो हि देहेश्च कर्म किं कर्तुमीश्वरः। सनत्कुमार उवाच गवां लक्षेन मे देवे विप्रस्य किं प्रयोजनम् दत्तस्यामूल्यरत्नस्य गवां प्रत्यर्पणेन च। स्वस्य स्वस्य स्वयं दाता लोकसर्वो जगत्त्रये कर्तुरेवेप्सितं कर्म भवेत् किं वा परिचया। दिगंबरं पुरकृत्वा भ्रमिष्यामि जगत्त्रयं बालकानां बालिकानां समूह स्मितकारणम्। इत्युक्त्वा ब्रह्मणा पुत्रो गृहीत्वा शंकरं मुने सन्निधो वासयामास तेजस्वी देवसंसदि। दृष्ट्वा शिवं गृह्यमाणं कुमारेण च पार्वती समुद्यता तनुं त्यक्तुं शुष्ककण्ठौष्टतालुका। विचिन्त्य मनसा साध्वेत् एवमेव दुरत्ययम् न दृष्टोऽभीष्टदेवश्च न च प्राप्तं फलं व्रते। एतस्मिन्नन्तरे देवाः पार्वती सहितस्तदा सद्यो ददृशुराकाशे तेजसां निकरं परम् कोटिसूर्य प्रभोर्ध्वं च प्रज्वलन्तं दिशो दश। कैलासशैलं पुरतः सर्वदेवाधिभिर्युतं सर्वाश्रयं घनाच्छन्नं विस्तीर्णं मण्डलाकृतिं तच्च दृष्ट्वा भगवतः स्तुष्टुवोस्ते क्रमेण च। विष्णुरुवाच ब्रह्माण्डानि च सर्वाणि यल्लोम विवरेषु च सोऽयं ते षोडशांशश्च केवयं यो महाविराट्। ब्रह्मोवाच वेदोपयुक्तं दृश्यं यत् प्रत्यक्षं द्रष्टुमीश्वर स्तोतुं तद्वर्णितुमहं शक्त किं स्तौमि तत्परः। महादेव उवाच ज्ञानाधिष्ठातृदेवोऽहं स्तौमि ज्ञानपरं च किम्। सर्वानिर्वचनीयं तं त्वां च स्वेच्छामयं विभुम्। धर्म उवाच अदृश्यमवतारेषु यदृश्य सर्वे जन्तुभिः किं स्तौमि तेजोरूपं तद्भक्तानुग्रहविग्रहं। देवा ऊचुः केवयं त्वत्कलांशाश्च किं वा त्वां स्तोतुमीश्वराः। स्तोतुं न शक्ता वेदायं न च शक्ता सरस्वती। मुनय ऊचुः
वेदान् पठित्वा विद्वांसो वयं किं वेदकारणम् स्तोतमीशानवाणी च त्वां वाङ्मनसयोपरम् सरस्वती उवाच वाग्धिष्ठातृदेवी मां वदन्ते वेदवादिनः किञ्चिन्न शक्ता त्वां स्तोतुम् अहो वाङ्मनसो परम् सावित्री उवाच वेदप्रसूरहं नाथ सृष्टा त्वत्कलया पुरा किं स्तौमि स्त्री स्वभावेन सर्वकारणकारणम् लक्ष्मीरुवाच त्वदंश विष्णो कान्ताहं जगत्पोषणकारिणी किं स्तौमि त्वत्कला सृष्टा जगतां बीजकारणम् हिमालय उवाच हसन्ति सन्तो मां नाथ कर्मणा स्थावरं परम् स्तोतुं समुद्यतं क्षुद्रः किं स्तौमि स्तोतुमक्षमः क्रमेण सर्वे तं स्तुत्वा देवाविररमुर्मुणे देव्यश्च मुनयः सर्वे पार्वती स्तोतुमुद्यतः धौतवस्त्रा जटाभारं बिभ्रति सुव्रताव्रते प्रेरिता परमात्मानं व्रताराध्यं शिवेन च ज्वलदग्ने शिखारूपा तेजो मूर्ति मति सती तपसां फलदा माता जगतां सर्वकर्मणां पार्वती उवाच कृष्णज्जानासि मां भद्र नाहं त्वां ज्ञातुमीश्वरी केवा जानन्ति वेदज्ञा वेदा वा वेदकारकाः त्वदंशास्त्वां न जानन्ति कथं ज्ञास्यन्ति ते कलाः त्वं चापि तत्त्वं जानासि किमन्ये जातुमीश्वराः सूक्ष्मात् सूक्ष्मतमो व्यक्तः स्थूलात् स्थूलतमो महान् विश्वस्त्वं विश्वरूपश्च विश्वबीजस्तनात्तनः कार्यं त्वं कारणं त्वं च कारणानां च कारणं तेजस्वरूपो भगवान् निर्विकारो निराश्रयः निर्लिप्तो निर्गुणसाक्षी स्वात्मा रामः परात्परः प्रकृतिशो विराड् बीजं विराड्रूपस्त्वमेव च सगुणस्त्वं प्राकृतिकः कलया सृष्टिहेतवे प्रकृतिस्त्वं पुमांस्त्वं च त्वदन्यो न क्वचिद् भवेत् जीवस्त्वं साक्षिणो भोगे स्वात्मन प्रतिबिम्बकं कर्मत्वं कर्मबीजं त्वं कर्मणां फलदायकः ध्यायन्ते योगिनस्तेजस्वदीयमशरीरियत् केचिच्चतुर्भुजं शान्तं लक्ष्मीकान्तं मनोहरम् वैष्णवाश्चैव साकारं कमणीयं मनोहरम् शङ्खचक्रगदापद्मधरं पीताम्बरं परम् द्विभुजं कमणीयं च किशोरं श्यामसुन्दरम् शान्तं
गोपांगनाकांतं रत्नभूषण भूषितं एवं तेजस्विनं भक्ताः सेवन्ते संततं मुदा ध्यायन्ते योगिनो यत् कुतस्तेजस्विनं विना तत्तेजोभिव्रतां देव देवानां तेजसा पुरा आविर्भूतासुराणां च वधाय ब्रह्मणा स्तुता नित्यातेजस्वरूपाहं धृत्वा वै विग्रहं विभो स्त्रीरूपं कमणीयं च विधाय समुपस्थिता मायया तव मायाहं मोहयित्वा सुरान् पुरा निहत्य सर्वाञ्चैलेन्द्रमघमं तं हिमालयम् ततोऽहं संस्तुता देवैस्तारकक्षेण पीडितैः अभवं दक्ष झायायां शिवस्त्रे पूर्वजन्मनि त्यक्त्वा देहं दक्षयज्ञे शिवाहं शिवनिन्दया अभवं शैलजायाया शैलाधीशस्य कर्मणा अनेक तपसा प्राप्तः शिवश्चात्रापि जन्मनि पाणिं जग्राहमे योगे भर्तितो ब्रह्मणा विभुः शृङ्गारजं च तत्तेजो नालभं देवमायया स्तौमि त्वामेव तेनेष्ट्वा पुत्रदुःखेन दुःखिता व्रते भवद्विधं पुत्रं लब्धुमिच्छामि साम्प्रतं देवेन विहिता वेदे साङ्गे स्वस्वामी दक्षिणा श्रुत्वा सर्वं कृपासिन्धो कृपां मे कर्तुमर्हसि इत्युक्त्वा पार्वती तत्र विरराम च नारद भारते पार्वती स्तोत्रं यशृणोति सुसंयतः सत्पुत्रं लभते नूनं विष्णुतुल्यपराक्रमं संवत्सरं हविष्याशे हरिमभ्यर्च्य भक्तितः सुपुण्यकव्रतफलं लभते नात्र संशयः कृष्णस्तोत्रमिदं ब्रह्मन् सर्वसम्पत्तिवर्धनं सुखदं मोक्षदं सारं स्वामी सौभाग्यवर्धनं सर्वसौन्दर्यबीजं च यशोराशिविवर्धनम् हरिभक्तिप्रदं तत्त्वज्ञानबुद्धिसुखप्रदम् इति श्रीब्रह्मवैवर्तमहापुराणे गणपतिखण्डे नारदनारायणसंवादे पुण्यकव्रते पतिदाने पार्वतीकृतं श्रीकृष्णस्तोत्रकथनं नाम सप्तमोऽध्यायः।